जितेन्द्रियं बुद्धिमतां वरिष्ठं वाताजनं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। राम रामेति रमे रामे मनोरमे सहस्रनाम ततुल्यं रामनामं वरानने। ॐ आवाहनं न जानामि तव आर्चनं पूजां चैव न जानामि क्षम्यतां परमेश्वरी। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत पूजितं मया देवी परिपूर्णं तदस्तु मे। नानासुगन्धपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिं मया देवी गृह्णां परमेश्वरी। कालो वर्षति पर्जन्यः पृथिवी सस्यः शालिनी राष्ट्रोऽयं क्षोभरहितो साधका सन्तो निर्भया। ॐ स्वस्ति प्रजाभ्यो परिपालयन्तां न्यायेन मार्गेण महीपालो भक्तभेषु शुभमस्तु नित्यं। लोकः समस्तः सुखिनः भवन्तु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्।